पूर्वार्धदशं स्कन्ध निरोधलीला। परब्रह्मावतरण केशव क्लेशनाशनः। भूमिभारावतरणो भक्तार्थाखिलमानसः। सर्वभक्तनिरोधात्मा लीलानन्तनिरोधकृत्। भूमिष्ठपरमानन्दो देवकी शुद्धिकारणम्। वसुदेवज्ञाननिष्ठसमजीवनिवारकः। सर्ववैराग्यकरणस्वलीलाधारशोधकः। मायाज्ञापनकर्ता च शेषसंभारसंभृति। भक्तक्लेशपरिज्ञाता तन्निवारणतत्परः। आविष्टवसुदेवांशो देवकी गर्भभूषणम्। पूर्णतेजोमयः पूर्णः कंसादृश्य प्रतापवान्। विवेकज्ञानदाता च ब्रह्माद्यखिलसंस्तुतः। सत्यो जगत्कल्पतरुर्नानारूपविमोहनः। भक्तिमार्गप्रतिष्ठाता विद्वन्मोहप्रवर्तकः। मूलकालगुणद्रष्टा नयनानन्दभाजनम्। वसुदेवसुखाब्धिश्च देवकीनयनामृतं। पितृमातृस्तुतः पूर्वसर्ववृत्तान्तबोधकः। गोकुलागतिलीलाप्तवसुदेवकरस्थिति। सर्वेशत्वप्रकटनो मायाव्यत्ययकारकः। ज्ञानमोहितदुष्टेशः प्रपञ्चास्मृतिकारणम्। यशोदानन्दनो नन्दभाग्यभूगोकुलोत्सवः। नन्दप्रियो नन्दसूनुर्यशोदायास्तनन्धयः। पूतनासुपयः पाता मुग्धभावातिसुन्दरः। सुन्दरी हृदयानन्दो गोपीमन्त्राभिमन्त्रितः। गोपालाश्चर्यरसकृत् शकटासुरखण्डनः। नन्दं व्रजजनानन्दी नन्दभाग्यमहोदयः। तृणावर्तवधोत्साहो यशोदाज्ञानविग्रहः। बलभद्रप्रियः कृष्णः सङ्कर्षणसहायवान्। रामानुजो वासुदेवो गोष्ठाङ्गणगतिप्रियः। किङ्किणीरवभावज्ञो वत्सपुच्छावलम्बनः। नवनीतप्रियो गोपीमोहसंसारनाशक। गोपबालकभावज्ञश्चौर्यविद्याविशारदः। मृत्स्नाभक्षणलीलास्य माहात्म्यज्ञानदायकः। धराद्रोणप्रीतिकर्ता दधिभाण्डविभेदनः। दामोदरो भक्तवश्यो यमलार्जुनभञ्जनः। बृहद्वनमहाश्चर्यो वृन्दावनगतिप्रियः। वत्सघाती बालकेलिर्बकासुरनिषूदनः। अरण्यभोक्ताप्यथवा बाललीलापरायणः। प्रोत्साहजनकश्चैव मघासुरनिषूदनः। व्यालमोक्षप्रदः पुष्टो ब्रह्ममोहप्रवर्धनः। अनन्तमूर्तिः सर्वात्मा जङ्गमस्थावराकृतिः। ब्रह्ममोहनकर्ता च स्तुत्य आत्मा सदा प्रियः। पौगण्डलीलाभिरतिर्गोचारणपरायणः। वृन्दावनलटागुल्मवृक्षरूपनिरूपकः। नादब्रह्मप्रकटनो वयः प्रतिकृतिस्वनः। बहिर्नृत्यानुकरणो गोपालानुकृतिस्वनः। सदाचारप्रतिष्ठाता बलश्रमनिराकृतिः। तरुमूलकृताशेषतल्पशायी सखिस्तुतः। गोपालसेवितपदः श्रीलालितपदाम्बुजः। गोपसम्प्रार्थितफलदाननाशितधेनुकः। काले अफणिमाणिक्यरञ्जितश्रीपदाम्बुजः। वृष्टिसञ्जीविताशेषगोपगोगोपिका प्रियः। लीलासम्पीतदावाग्नि कलम्बवधपण्डितः। दावाग्न्यावृतगोपालदृष्ट्याच्छादनवह्निपः। वर्षा शरद्विभूतिश्रीर्गोपी कामप्रबोधकः। गोपीरत्नस्तुताशेषवेणुवाद्यविशारदः। कात्यायनी व्रतव्याज सर्वभावाश्रिताङ्गनः। सत्सङ्गतिस्तुतिव्याजस्तुतवृन्दावनाङ्घ्रिपः। गोपक्षुच्छान्ति संव्याजविप्रभार्या प्रसादकृत्। हेतुप्राप्तेन्द्रयागस्वकार्यगोसवबोधकः। शैलरूपकृताशेषरसभोगसुखावः। लीलागोवर्धनोद्धारपालितस्वव्रजप्रियः। गोपस्वच्छन्दलीलार्थगर्गवाक्यार्थबोधकः। इन्द्रधेनुस्तुतिप्राप्तगोविन्देन्द्राभिधानवान्। व्रतादिधर्मसंसक्तनन्दक्लेशविनाशकः। नन्दादिगोपमात्रेष्टवैकुण्ठगतिदायकः। वेणुवादस्मरक्षोभमत्तगोपीविमुक्तिदः। सर्वभावप्राप्तगोपीसुखसंवर्धनक्षमः। गोपीगर्वप्रणाशार्थतिरोधानसुखप्रदः। कृष्णभावव्याप्तविश्वगोपीभावितवेषधित्। राधाविशेषसम्भोगप्राप्तदोषनिवारकः। परमप्रीतिसङ्गीतसर्वाद्भुतमहागुण। मानपनोदनाकन्दगोपीतिष्टिमहोत्सवः। सम्भाषा विशारद रासोत्सव महासौख्य गोपी सम्भोग सागर। जलस्थलरति व्याप्त गोपी दृष्ट्यभिपूजितः शास्त्रानपेक्षकामैकमुक्ति द्वारविवर्धनः। सुदर्शनं हासर्पग्रस्तनन्दविमोचकः गीतमोहितगोपीधृक् शङ्खचूड विनाशक। गुणसङ्गीतसन्तुष्टिर्गोपी संसारविस्मृतिः अरिष्टमथनो दैत्यबुद्धिव्या मोहकारक। केशिघाति नारदेष्टो व्योमासुरविनाशकः। अक्रूरभक्तिसम्राथपादरेणु महानिधि। रथावरोह शुद्धात्मा गोपीमानसहारकः। हृदसन्दर्शिताशेषवैकुण्ठा क्रूरसंस्तुतः। मथुरागमनोत्साहो मथुरा भाग्यभाजन। मथुरा नगरे शोभादर्शनोत्सुकमानसः। दुष्टरञ्जकघाति च भायकार्चितविग्रह। वस्त्रमाला सुशोभाङ्ग कुब्जाले अन्भूषितः। कुब्जासुरूपकर्ता च कुब्जारतीवरप्रदः। प्रसादरूपसन्तुष्ट हरकोदण्डखण्डनः। शकलाहतकंसाप्तधनुरक्षक सैनिकः। जाग्रत्स्वप्नभयव्याप्तं मृत्युलक्षणबोधकः। मथुरामल्ल ओजस्वी मल्लयुद्धविशारदः। सत्य कुवलया पीडघाति चाणूरमर्दनः। लीलाहत महामल्ल शलतोशलघातकः। कंसान्तको जितामित्रो वसुदेव विमोचकः। ज्ञाततत्त्वपितृज्ञानमोहनामृतवाङ्मयः। उग्रसेन प्रतिष्ठाता यादवाधिविनाशकः। नन्दादिसान्त्वनकरो ब्रह्मचर्यव्रते स्थितः। गुरुशुश्रूषणपरो विद्यापारमितेश्वरः। सान्दीपनिमृतापत्यदाता कालान्तकादिजित्। गोकुलाश्वासनपरो यशोदानन्दपोषकः। गोपिकाविरह व्याजमनोगतिरतिप्रदः। समुद्धव भ्रमरवाक् गोपिकामोहनाशकः। कुब्जारतिप्रदो क्रूरप्रवृत्तिकृतभूगृह। वृथा दुःखप्रणेता च पाण्डवानां सुखप्रदः। इति पूर्वार्धदशं स्कन्धनामानि। उत्तरार्धदशमस्कन्ध निरोधलीला। जरासन्धसमानितसैन्यघाती विचारकः। यवनव्याप्तमथुराजनदत्तकुशस्थलिः। द्वारकाद्भुतनिर्माणविस्मापितसुरासुरः। मनुष्यमात्रभोगार्थभूम्यानितेन्द्रवैभवः। यवनव्याप्तमथुरानिर्गमानन्दविग्रहः। मुचुकुन्दमहाबोधयवनप्राणदर्पः। मुचुकुन्दस्तुताशेषगुणकर्ममहोदयः। फलप्रदानसन्तुष्टिर्जन्मान्तरितमोक्षदः। शिवब्राह्मणवाक्याप्तजयभीतिविभावनः। प्रवर्षणप्रार्थिताग्निदानपुण्यमहोत्सवः। रुक्मिणीरमणः कामपिता प्रद्युम्नभावनः। स्यमन्तकमणिव्याजप्राप्तजाम्बवतीपतिः। सत्यभामा प्राणपतिः कालिन्दीरतिवर्धनः। मित्रविन्दापतिः सत्यापतिर्वृषनिषूदनः। भद्रावाञ्छितभर्ता च लक्ष्मणावरणक्षमः। इन्द्रादिप्रार्थितवधनरकासुरसूदनः। मुरारि पीठहन्ता च ताम्रादिप्राणहारकः। षोडशस्त्रीसहस्रेशः छत्रकुण्डलदानकृत्। पारिजातापहरणो देवेन्द्रमदनाशकः। रुक्मिणी समसर्वस्त्रिसाध्यभोगरतिप्रदः। रुक्मिणी परिहासोक्तिवाक्तिरोधानकारकः। पुत्रपौत्रमहाभाग्यगृहधर्मप्रवर्तकः। शम्बरान्तकसत्पुत्रविवाहहतरुक्मिकः। उषापहृतपौत्रश्रीर्बाणबाहुनिवारकः। शीतज्वरभयव्याप्तज्वरसंस्तुतषड्गुणः। शङ्करप्रतियोद्धा च द्वन्द्वयुद्धविशारदः। नृगपापप्रभेत्ता च ब्रह्मस्वगुणदोषदृक्। विष्णुभक्तिविरोधैकब्रह्मस्वविनिवारकः। बलभद्राहितगुणो गोकुलप्रीतिदायकः। गोपीस्नेहैकनिलयो गोपीप्राणस्थितिप्रदः। वाक्यातिगामि यमुनाहलाकर्षणवैभवः। पौण्ड्रकत्याजितस्पर्ध काशीराजविभेदनः। काशीनिदाहकरणः शिवभस्मप्रदायकः। द्विविधप्राणघाती च कौरवाखर्वगर्वनुत। लाङ्गलाकृष्टनगरी संविघ्नाखिलनागरः। प्रपन्नाभयदः साम्बप्राप्तसन्मानभाजनं। नारदान्विष्टचरणो भक्तविक्षेपनाशकः। सदाचारैकनिलयः सुधर्माध्यासितासनः। जरासन्धावरुद्धेन विज्ञापितनिजक्लमः। मन्त्युद्धवादिवाक्योक्तप्रकारैकपरायणः। राजसूयादिमखकृत् सम्प्रार्थितसहायकृत्। इन्द्रप्रस्थप्रयाणार्थमहत्सम्भारसम्भृतिः। जरासन्धवधव्याजमोचिताशेषभूमिपः। सन्मार्गबोधको यत्निक्षितिवारणतत्परः। शिशुपालहतिव्याजजयशापविमोचकः। दुर्योधनाभिमानाभिशोषभञ्जनः। शाल्वविनाशकः। दन्तवक्त्रवधव्याजविजयाघौघनाशकः। विदूरथ प्राणहर्ता न्यस्तशस्त्रास्त्रविग्रहः। उपधर्मविलिप्ताङ्गसूतघाती वरप्रदः। बल्वलप्राणहरणपालितर्षिश्रुतिक्रियः। सर्वतीर्थाघनाशार्थतीर्थयात्रा विशारदः। ज्ञानक्रियाविभेदेष्टफलसाधनतत्परः। सारथ्यादिक्रियाकर्ता भक्तवश्यत्वबोधकः। सुदामारङ्कभार्यार्थभूम्यानितेन्द्रवैभवः। रविग्रहनिमित्ताप्तकुरुक्षेत्रैकपावनः। नृपगोपी समस्तस्त्रीपावनार्थाखिलक्रियः। ऋषिमार्गप्रतिष्ठाता वसुदेवमखक्रियः। वसुदेवज्ञानदाता देवकी पुत्रदायकः। अर्जुनस्त्रीप्रदाता च बहुलाश्वस्वरूपदः। श्रुतदेवेष्टदाता च सर्वश्रुतिनिरूपितः। महादेवाद्यतिश्रेष्ठो भक्तिलक्षणनिर्णयः। वृकग्रस्तशिवत्राता नानावाक्यविशारदः। नरगर्वविनाशार्थहृतब्राह्मणबालकः। लोकालोकपरस्थानस्थितबालकदायकः। द्वारकास्थमहाभोगनानास्त्रीरतिवर्धनः। मनस्तिरोधानकृतव्यग्रस्त्रीचित्तभावितः। इति उत्तरार्धदशम् स्कन्धनामानि।